श्री गणपति अथर्व शीर्ष ओम नमस्ते गणपतये। ओम भद्रम कर्णे विश्रुणयाम देवाः भद्रम पश्येमाक्षवीर्यजत्राः स्थिरेरंगे सुष्टवांशस्तनुभिः व्यसेम देवहितं यदायु। स्वस्ति नहिंद्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्ताक्षयो वरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि अवत्वं माम अववक्तारं अवश्रोतारं अवदातारं अवधातारं अवानुचामवशिष्यम् अपुरस्तात् अपदक्षिणातात् अपश्चातात् अवोत्तरातात् अपचोर्ध्वातात् अपधरातात् सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्मामयः त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वजगदिदं ततो जायते सर्वजगदिदं त्वत्तिष्ठति सर्वजगदिदं त्वयि लयमेष्यति सर्वजगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभ त्वं चत्वारि वाक्पदानि त्वं गुणात्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरूपम्। गणादिपूर्वमुच्चाय वर्णादिस्तदन्तरम् अनुस्वारपरतरः अर्धेन्दुलसितं तारेणरिद्धम् एतत्त्वमनस्वरूपं गकारः पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारशान्तरूपं विन्दुरुत्तररूपं नादसन्धानं संहृतासन्धि। सहसा गणेशविद्या गणकः ऋषि निश्चिद्रगायत्रिछन्दः गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशं कुशधारिणं रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु पूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम्। आविर्भूतं च सृष्ट्यादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तस्तूलम्बोदर एकदन्ताय विघ्नाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षयोधिते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेन वाद्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते। सायं धियानो दिवस्कृतं पापनाश्यति प्रातर्धियानो रात्रिकृतं पापनाश्यति सायं प्रातः प्रयुञ्जानो पापो अपापो भवति।
सर्वत्राधियानो अपविग्नो भवति धर्मार्थकाम मोक्षम च विन्दति। इदम् अथर्वशीर्षम शिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्तवर्तनाद्य यं यं काम मदिते तं तमनेन साधयेत्। अनेन गणपति अविसिञ्चति सौभाग्मी भवति। चतुर्थ्या मनुष्यं जपति स विद्यावान् भवति। इत्यर्थवन्वाक्यं ब्रह्मादवर्णं विद्यान् विभेति कदाचनेति। यो दुर्वाङ्कुर्यजति स वैष्णवोपमो भवति। यो लाजेर्यजति सो यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यस्य साजसमिद्विर्यजति स सर्वं लभते स सर्वं लभते। अष्टो ब्रह्मणान् समग्रग्राहित्वा सूर्यवर्चस्वी भवति। सूर्यग्रह महानद्यां प्रतिमा सन्निधो वाजपत्वा सिद्धिर्मन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते। स सर्वविद् भवति स सर्वविद् भवति य एवं वेद। इत्युपनिषद। ॐ शान्तिः शान्तिः शान्तिः।